श्रीगुरुभ्यो नमः। हरिः ओम्। उद्धन्यमानमस्य अमेध्यम् अपपाप्मानै यजमानस्य हन्तो शिवानः सन्तु प्रतिशश्चतस्रः षण्णो माता पृथिवी तोकसाता षण्णो देवेरभिष्टये आपो भवन्तु पीतये शंयोरभिस्रवन्तु नः वैश्वानरस्य रूपं पृथिव्यां परिसृसा स्योनमाविशन्तु नः यदिदं दिवो यददः पृथिव्याः संविधाने रोदसी संजज्ञाने रोदसी सम्बभूवतुः ऊषान् कृष्णमवतु कृष्णमूषाः इहो भयोर्यज्ञियमागमिष्ठाः ओतेः कुर्वाणो यत्पृथिवीमचरः गुहाकारमाघुरोपं प्रतीत्य तत्ते न्यक्तमिह सम्भरन्तः शतं जीवेम शरदः सवीराः ऊर्जं पृथिव्यारसमाभरन्तः शतं जीवेम शरदः पुरोचेः वम्रेभिरणुविक्तं गुहासो श्रोत्रं दौर्व्यवधिरा भवामः प्रजापतिसृष्टानां प्रजानां क्षुधोपहत्यै सुवितन्नो अस्तु उपप्रभिन्नमिषमोर्जं प्रजाभ्यः सोदङ्ग्रहेभ्यो रसमाभरामि यस्य रूपं बिभ्रति मामविन्दते गुहा प्रविष्टागं शरीरस्य मध्ये तस्येदं विहतमाभरन्तः अचम्बट्कारमस्यां विधेम यत्पर्यपश्यत् शरीरस्य मध्ये पूर्वेमपश्यत् जगतः प्रतिष्ठां तद्पुष्करस्यागतनाद्धिजातं पर्णं पृथिव्याः प्रथनगुं हरामे याभिरदृगं हज्जगतः प्रतिष्ठां पूर्वेमिमां विश्वजनस्य भर्त्रीं तानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भूतममृतं प्रजासो तत्संहरन्नुत्तरतो निधाय अतिप्रयच्छन्दुरितिन्दरेयम् अश्वारोपं कृत्वा यदश्वत्थे तिष्ठा संवत्सरं देवेभ्यो निलाय तत्ते न्यक्तमिह सम्भरन्तः शतं जीवेम शरदः सवीराः ऊर्जः पृथिव्याच्छित्थितोऽसि वनस्पते शतवलुषो विरोह त्वया वयमिषमोर्जं मदन्तः रायस्पोषेण समिषामदेम गायत्र्या श्रियमाणस्य यत्ते वर्णमपतत्तृतीयस्यैति बोधि सोऽयं पर्णः सोमपर्णाद्धिजातः ततो हरामि सोमपीठस्यावरुध्ये देवानां ब्रह्मवादं वदतां यत् उपासना शुश्रवावे श्रुतोऽसि ततो मामाविशत ब्रह्मवर्चसं तत्संभरकृस्तदवरुन्धेय साक्षात् यया ते सृष्टस्याग्नेः हेतिमशमयत् प्रजापतिः तामिमामप्रदाहाय शमेकं शान्तिर्हराम्यहं यत्ते सृष्टस्य यतः इतङ्कतम्भा आच्छज्जातवेदः तया भासा संमितः पुरुन्नो लोकमनुप्रभाहि यत्ते तान्तस्य हृदयमाच्छिन्नं जातवेदः मरुतोऽद्भिस्तमयित्वा एतत्ते तदशने सम्भरामि सात्माग्ने सहृदयो भवेह चित्र्यादश्वत्थात् सम्भृता बृहत्यः शरीरमभिसर्गस्कृतास्थ प्रजापतिना यज्ञमुखेन संमिताः तिस्रस्त्रिविद्भिर्मिथुनाः प्रजाति अश्वत्थाद्धब्जवाहाद्धिदाताम् अग्नेस्तनो यज्ञियागुं सम्भरामि शान्तयोनिकं च मे गर्भम् अग्नये प्रजनयितवे यो अश्वत्थस्य मे गर्भः आरुरोहत्वे सजा तन्ते हरामि ब्रह्मणा यज्ञैः केतभिः सह यन्त्वा समभरं जातवेदः यथा शरीरं भूतेषु न्यक्तं सुसंहृतस्येद शिवः प्रजाभ्यः ऋन्नो लोकमनुनेषु विद्वान् प्रवेधसे कवये मेध्याय वचो वन्दार वृषभाय वृष्णे यतो भयमभयं तन्नो अस्तु अवदेवान् यजेहेड्यान् समिधाग्निन्दवस्यता घृतेर्बोधयता तिथिम् आस्मिन् हव्यातु होतना पत्नाग्ने हविष्मतेः घृताचेर्यन्तो हर्यत दुषस्व समिधो मम तन्त्वा समिद्भिरङ्गिरः घृतेन वर्धयामसे बृहच्छोचाय विष्ठ्या समिध्यमानः प्रथमो न धर्मः समक्तुभिरज्यते विश्ववारः शोतिष्केशो घृतनिर्निक्तावकः सुयज्ञो अग्निर्यजधाय देवान् घृतप्रतीको घृतयोनिरग्निः घृतैः समिद्धो घृतमस्यान्नम् घृतपृषस्वासरितो वहन्ते घृतं पिबन् स्वयदा यक्षिते देवान् आयग्दा अग्ने हविषो दुषानः घृतप्रतीको घृतयोनिरेधे घृतं पीत्वा मधुचारगव्यं पितेव पुत्रमभिरक्षदादिमं
त्वामग्ने समिधानय्यविष्ठा देवादोतं चक्रिरे हव्यवाहम् पुनर्जयतं हृतयोनिमाहुतं तेषं चक्षुर्दधिरे चोदयन्वदे त्वामग्ने प्रतिबाहुतं हृदेन सुम्नायवस्सु शमिधा समीधिरे सवावृधान ओषधीभिरुक्षितः पुनर्जया पुंसि पार्थिवादितिष्ठसे घृतप्रतीकं वरतस्य धूर्षदम् अग्निं मित्रन्न समिधानरिञ्जते इन्धानो अक्रोवितथेषु तेज्यते शुक्रवर्णामुदनो एपुंसते धियम् प्रजा अग्ने संवासया आशाश्चपशुभिः सह राष्ट्राण्यस्माधेः नान्यासन् सवितुस्सवे महे विष्पत्ने सदने ऋतस्य अर्वाची एतन्धरुणेरयीनाम् अन्तर्वत्ने जन्यं जातवेदसम् अध्वराणान्तवेधः पुरोगाम् आरोहतं दशतकं चक्वरेर्मम ऋतेनाग्न आयुषा वर्चसा सह जोग्जीवं त उत्तरामुत्तरागुं समां दर्शमहं पौर्णमासे यज्ञै यथायुजे ऋत्वयवते स्थोऽग्निरेदसो नरभं तथा थान्ते वामहन्तते यच्छत्यै यद्वीरं विभृतः तच्छत्यै यद्वीरं विभृतः वीरं जनयिष्यथः ते मत्प्रातः प्रतनिष्येथे ते मा प्रजाते प्रतनयिष्यथः प्रतया पशुभिर्ब्रह्मवर्चसेन सुवर्गे लोके अनृतात् सत्यमुपैमे मानुषाद्देव्यमुपैमे देवीं वाजै यच्छामि शल्कैरग्निमिन्धानः उभो लोकौ सनेमहम् उभयोर्लोकयोरुद्ध्वा अतिमृत्युं दराम्यहम् जातवेदो भुवनस्य रेतः यः सिञ्च तपसो यच्च निष्यथे अग्निमश्वत्थाददेहव्यवाहम् शमे गर्भाज्जनयनयो मयो भोः अयन्ते योनिरित्प्रियः यतो जातो अरोचथाः तञ्जानन्नग्न आरोह अथानो वर्धयारयिम् अपेतवेतवितसर्पतातः येऽत्र स्थपुराणा ये च नूतनाः अदादितयमोपसानं पृथिव्याः अक्रण्यमं पितरो लोकमस्मै अग्नेर्भस्मास्यग्नेः पुरेशमसि संज्ञानमसि कामधर्णम् ऐते कामधरणं भूयात् संवत्सृजामि हृदयानि सकं सृष्टं मनोऽस्तु वः सकं सृष्टं ज्ञानोऽस्तु वः संयावः प्रियास्तनुवः संप्रिया हृदयानि वः आत्मा वो अस्तु संप्रियः संप्रियास्तनवो मम कल्पेतान्द्या वा पृथिवी कल्पन्तामाप ओषधेः कल्पन्तामग्नयः पृथक् मम ज्येष्ठ्याय संवृताः येऽग्नयः समनसः अन्तराद्या वा पृथिवी वासन्तिकावृतो अभिकल्पमानाः इन्द्रमिव देवाभिसंविशन्तो विवस्वावीर्येण पृथिव्ये महिम्ना अन्तरिक्षस्य पोषेण सर्वपशुमादधे अजीजिनन्नमृतं मर्त्यासः अस्त्रेमानिं तरणिं वीडुचम्भं दशस्वसारोग्रवः समेतेः पुमागं संजातमभिसकं प्रपन्तां प्रजापते स्वा प्राणेनाभिप्राणिमे पोष्णः पोषेण मह्यम् दीर्घायुत्वाय शतशारदाय शतकं शरद्धायुषे वर्चसे जीवात्मै पुण्याय अहं त्वदस्मि मतसि त्वमेतत् ममासयो निस्तवयोनिरस्मि ममेव सन्वः अग्न्यग्ने पुत्रः पित्रे लोककृत्यातवेदः प्राणे त्वामृतात्मा दधामि अन्नादमन्नाद्याय गोप्तारं गुप्ते सुगारः पत्यो वेदः नरादेः उषसः श्रेयसे श्रेयसेर्दधत् अग्ने सपत्नागुम् अपपाधमानः रायस्पोषमिषमोर्जमस्मासु धेः इमा उमामुपतिष्ठन्तरायः आभिर्पदाभिरह संवसेय इहो इडा तिष्ठति विश्वरूपे मध्ये वसोऽर्तीतिः जातवेदः ओदसे बलायत्पोत्यच्छे वृषणे शुष्मायायुषे वृक्षते सपत्रतो रसि वृत्रतोः यस्ते देवेषु महिमासु वर्गः यस्त आत्मा पशुषु प्रविष्टः पुष्टिर्याचे मनुष्ये गपप्रथे तया नोऽग्ने दिशमानयेः दिवः पृथिव्याः पर्यन्तरिक्षात् पादात् पशुभ्योऽध्योषधेभ्यः यत्र यत्र जातवेदः सम्बभूथ ततो नोऽग्ने दिशमानयेः प्राचीमनप्रतिशम्प्रेः विद्वान् अग्नेरग्ने परो अग्निर्भवेः विश्वा आशादेत्या नो बिभाहे ओर्जन्नोधेद्विपते चतुष्पदे अन्वग्निरक्षसामग्रमख्यते अन्वहानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रा च रश्मीन् अनुद्या वा पृथिवी आततान विक्रमस्व महागुम्बसे ते दिशन्मानुषेभ्यः त्रिषु लोकेषु
जागृहे यदिदन्ति वो यददः पृथिव्याः संविधाने रोदसी सम्बभोवतुः दयो पृष्ठे सीततु जातवेदाः शम्भोः प्रजाभ्यस्तनवेस्यो नः प्राणन्तामृत आदधामे अन्नादमन्नाद्याय गोप्तारं गुप्ते यत्ते शुक्रं मत्तुः शुक्रातनोः शुक्रं ज्योतिरदस्रं तेन मे देदिहिते नत्वादधे अग्निना आग्ने ब्रह्मणा आनशे व्यानशे सर्वमायर्व्यानशे नर्यप्रजां मे गोपाय अमृतत्वाय देवसे जातान्यनिष्यमानाञ्च अमृते सत्ये प्रतिष्ठिताम् अधर्मभितुं मे गोपाय असमन्नमिहायुषे अतद्धायोषी ततनो अविषन्नः पितृङ्गृण शग्रस्य पशोन्मे गोपाय विपादो ये चतुष्पदः अष्टाशभाश्च यैः अग्ने एचैकशभा आशुगाः सप्रतसभां मे गोपाय एचसभ्याः सभासदः दानिन्द्रियावतः कुरु सर्वमायुर्वासदाम् अहेबध्रियमन्त्रं मे गोपाय यमृषयस्त्रैविदा विदुः ऋतः सामानीयजोगुंषे साहिश्वेरमृता सतां चतुष्शिखण्डाय वतिस्वपेशाः निसप्तदेका भुवनस्य मध्ये कर्मृज्यमाना महते सौभगाय मह्यन्धुक्ष्मयजमानाय कामान् यहेव सन्तत्र सतो वोऽग्नयः प्राणेन वाचा मनसा बिभर्मे तिरोमा सन्तमायुर्मा प्रहासेत् ज्योतिषा वो वैश्वानरेणोपतिष्ठे पञ्चधाग्नीन् व्यक्रामत् विराट्सृष्टा प्रजापतेः ऊर्ध्वारोहद्रोहिणी योनिरग्नेः प्रतिष्ठितिः नवेतान्यहानि भवन्ति नववेषु वर्गालोकाः यदेतान्यहान्युपयन्ते नवस्वेव तत्सु वर्गेषु लोकेषु तत्रिणः प्रतिष्ठन्तो यन्ते अग्निष्टोमाः परः सामानः कार्या इत्याहुः अग्निष्टोमसंहितस्सु वर्गो लोक इति द्वादशाग्निष्टोमस्य स्तोत्राणि द्वादशमासाः संवत्सरः तत्तन्नसोक्ष्यम् उक्थ्या एव सप्तदशाः परः सामानः कार्याः पशवो वा उक्थानि पशो नाम वरुध्ये विश्वतिदभितितावग्निष्टोमौ उक्थ्याः सप्तदशाः परः सामानः ते उक्थ्याः सप्तदशाः परः सामानः ते सत्कृस्तता विराटमभिसम्पद्यन्ते द्वे चर्चावतिरिच्येते एकया गौरतिरिक्तः एकयायुरो नः सुवर्गो वे लोको ज्योतिः ओर्विराट् सुवर्गमेव तेन लोकमभिजयन्ते यत्परगं राथन्तरं तत्प्रथमेऽहङ्कार्यम् बृहद्विदेये वैरोपं तृतीये वैराजं चतुर्थे शाक्वरं पञ्चमे रेवतगं षष्ठे तदपृष्ठेभ्यो नयन्ते सन्तनय एते ग्रहा गृह्यन्ते अतिग्राह्याः परः सामसो इमाने वेते लोकान् सन्तन्वन्ते मिथुना एते ग्रहा गृह्यन्ते अतिग्राह्याः परः सामसो मिथुनमेव तैर्यजमाना वरुन्धते बृहत्पृष्ठं भवते बृहत्वे सुवर्गो लोकः बृहदेव सुवर्गलोकयन्ते त्रयस्त्रिगुंषि नाम सामा आद्यन्दिने पवमाने भवते त्रयस्त्रिगुं षड्वे देवताः देवता एवावरुन्धते एवा इतः परा आन्तगुं संवत्सरमुपयन्ते हेनन्ते स्वस्तितमष्टपते अथ ये मुतोर्वाञ्चमुपयन्ते ते हेनद्युस्वस्तितमष्टपते एतद्वा अमुतोर्वाञ्चमुपयन्ते यदेवम् एतद्वा अमुतोर्वाञ्चमुपयन्ते यदेवं यो खलु वाव प्रजापतिः स उपेवेन्द्रः तद् देवेभ्यो नयन्ते सन्ततिर्वा एते ग्रहाः यत्परः सामानः विशोभान्दिवा कीर्त्यम् यथा शालायै पक्षसि एवकं संवत्सरस्य पक्षसि यदेतेन गृह्येर्न विशोते संवत्सरस्य पक्षसि व्यवस्रकं सेयाताम् आर्तिमार्च्छेयोः यदेते गृह्यन्ते यथा शालायै पक्षसि मध्यमं वंशमभिसमायच्छति एवकं संवत्सरस्य पक्षसेति वाकीर्त्यमपि सन्तन्वन्ते आर्तिमार्च्छन्ते एकविपुंशमहर्भवते शुक्राग्राग्रहा गृह्यन्ते प्रत्युत्तब्धे स यत्पाय सौर्य एततः कुशला लभ्यते सौर्योऽतिग्राह्यो गृह्यते अहरेव रूपेण समर्थयन्ते अथो न एवेष बले क्रियते सप्तेतरहरतिग्राह्या गृह्यन्ते सप्तवेशे ऋषण्यः प्राणाः असावादित्यस्य नः प्रजानाम्
शीर्षण्येव प्रजानां प्राणान् दधाते तस्मात् सप्तशीर्षन् प्राणाः इन्द्रावृत्रगं हत्वा असलान् पराभाव्य स इमान् लोकान् अभ्युदयत् तस्यासो लोको न विदितः आसीत् तं विश्वकर्मा भूत्वाभ्युदयत् यद्वैश्वकर्मणो गृह्यते स्वर्गस्य लोकस्याभिजित्ये प्रवायेते अस्मान् लोकाच्च वन्दे एवैश्वकर्मणं गृह्णते आदित्यश्वो गृह्यते इयं वादितिः अस्यामेव प्रतिष्ठन्ते अन्यो गृह्यते विश्वान्येवान्येन कर्माणि कुर्वाणायन्ते अस्यामन्येन प्रतिष्ठन्ते तावापराधात् संवत्सरस्यान्यो गृह्यते तावुभौ सह महाव्रते गृह्यते यज्ञस्यैवान्तं गत्वा उभयोर्लोकयोः प्रतिष्ठन्ते अर्घ्यमुक्तं भवते अन्नाद्यस्यावरुध्ये एकविपुंशे एक भवते एतेन वै देवा एकविपुंशेन आदित्यमित उत्तमकं सुवर्गं लोकमारोहयन् स वा एष इत एकविपुंशः तस्य दशापस्तादहानि दश परस्तात् स वा एष विराज्युभयतः प्रतिष्ठितः विराजिः वा एष उभयतः प्रतिष्ठितः तस्मादन्तरे मो लोको यन् सर्वेषु सुवर्गेषु लोकेष्वभिदपन्नेति देवा वा आदित्यस्य सुवर्गस्य लोकस्य पराचोतिपादादपि भयोः पञ्छन्दोभिरदृगं हन्धृत्ये देवा वा आदित्यस्य सुवर्गस्य लोकस्य अवाचोपपादादपि भयोः तं पञ्चभिरश्मिभिरुदवयन् तस्मादेकविगुंशे हन् पञ्चदिवाकीर्त्यानि क्रियन्ते रश्मयो वै दिवाकीर्त्यानि गायत्रे ते गायत्रेषोत्तरयोः उपमानयोः महादिवाकीर्त्यगं होदः पृष्ठं विकर्णं ब्रह्मसामं भासोऽग्निष्टोमः अथेतानि पराणि परैर्वै देवा आदित्यगं सुवर्गं लोकमपारयन् यदपारयन् तत्पराणां परत्वं पारयन्तेनं पराणि य एवं वेद अथेतानि स्पराणि स्परैर्वै देवा आदित्यगं सुवर्गं लोकमस्पारयन् यदस्पारयन् तत्स्पराणादुस्परत्वं स्पारयन्तेनग्निस्पराणि य एवं वेद अप्रतिष्ठां वा एते गच्छन्ते येषां संवत्सरेणाप्तेथ एकादशिन्याप्यते वैष्णवं वा फलमालभन्ते यज्ञो वै विष्णुः यज्ञमेवालभन्ते प्रतिष्ठित्ये ऐन्द्राग्नमालभन्ते इन्द्राग्नि वै देवानामयातयामानौ ये एव देवते अयातयाम्नि ते एवालभन्ते वैश्वदेवमालभन्ते देवता एवावरुन्धते द्यावा पृथिव्यान्धेनमालभन्ते द्यावा पृथिव्योरेव प्रतिष्ठन्ते वायव्यं वत्समालभन्ते वायुरेवेभ्यो यथायतनाद् देवता वरुन्धे आदित्यामपि वशामालभन्ते इयं वादितिः अस्यामेव प्रतिष्ठन्ते मैत्रावरुणेमालभन्ते मित्रेणैव यज्ञस्य स्विष्टकं शमयन्ते वरुणेन दरिष्टं प्राजापत्यं तु परं महाव्रत आलभन्ते प्राजापत्योऽतिग्राह्यो गृह्यते अहरेव रूपेण समर्थयन्ते अथो अन्न एवेष बलिह्रियते आग्नेयमालभन्ते प्रतिप्रज्ञात्यै अदपेत्वानुवा एते पूर्वैर्मासेन वरन्दते यदेते गव्याः पशवः आलभ्यन्ते प्रियं भ्रातृव्यमभ्य उभयेषां पशो नाम वरध्ये यदतिरिक्तामेकादशिनीमालभेरन् अप्रियं भ्रातृव्यमभ्यतिरिच्येत् अप्रियं भ्रातृव्यमभ्यतिरिच्येत यद्वोद्वो पशो समस्ययोः कनीय आयुः कर्वेरन् यदेते ब्राह्मणवन्तः पशव आलभ्यन्ते अप्रियं भ्रातृव्यमभ्यतिरिच्यते कनीय आयुः कर्वते प्रजापतिः प्रजा सृष्ट्वा वृत्तोषयते तन्नेव भूतानागुं रसन्ते संभृत्य तेनेनमभिषज्यन् महानववर्तेते तन्महाव्रतस्य महाव्रतत्वं महद्व्रतमिति तन्महाव्रतस्य महाव्रतत्वं महतो व्रतमिति तन्महाव्रतस्य महाव्रतत्वं पञ्चविंशस्तमा भवते चतुर्विंशत्यर्थमासः संवत्सरः यद्वा एतस्मिन् संवत्सरे प्राजायत तदन्नं पञ्चविंशमभवते मध्यतः क्रियते मध्यतो ह्यन्नमचितं धिनोति अथो मध्यत एव प्रजानामुद्धीयते अथ यद्वा इदमन्ततः क्रियते तस्मादुदन्ते
तस्मादुदन्ते प्रजाः समेधन्ते अन्ततः क्रियते प्रजननायैव त्रिवक्षिरो भवति त्रेधा विहितगुंहिशिरः लोमछवीरस्थि परातास्तवन्ते तस्मात् तत्सदृगेव न मेद्यतो न मेद्यते न कृष्यतो न कृष्यते पञ्चदशोऽन्यः पक्षो भवति सप्तदशोऽन्यः तस्माद्वयागस्यन्यतरमर्धमभिपर्यावर्तन्ते अन्यतरको हि तद्गरे यः क्रियते पञ्चविंश आत्मा भवति तस्मान्मध्यतः पशवो वरिष्ठाः एकविंशं पुच्छम् विपदास्तवन्ते प्रतिष्ठित्ये सर्वेण सह स्तवन्ते सर्वेण ह्यात्मनात्मन्वे सहोत्पतन्ते एकैकामुच्छिकं सन्ते आत्मन्यह्यङ्गानि बद्धानि न वा एतेन सर्वः पुरुषः यदि त इतो लोमानि ततो नखान् परिमादः क्रियन्ते तान्येव तेन प्रत्युप्यन्ते औदुम्बरस्तल्पो भवति ऊर्ध्वान्मुदुम्बरः ऊर्ज एवान्नाद्यस्यावरध्ये यस्य तल्पसद्यमनभिजितः स्यात् स देवानागं साम्यक्षे तल्पसद्यमभिधयान् तल्पसद्यमभिधयानीति तल्पमारिह्योऽध्यायेत् तल्पसद्यमेवाभिधयते यस्य तल्पसद्यमभिजितः स्यात् स देवानागं साम्यक्षे तल्पसद्यं मा पराजेषेति तल्पमारिह्योऽध्यायेत् न तल्पसद्यं पराजयते प्लेङ्खेशगुंसते महो वै प्लेङ्खः महस एवान्नाद्यस्यावरध्ये देवासुराः संयत्ता आसन् त आदित्यव्यायच्छन्द तन्देवाः समदयन् ब्राह्मणश्च शूद्रश्च कर्मकर्ते व्यायच्छेते देव्यो वै वरुणो ब्राह्मणः असव्यः शूद्रः इमे रात्सुरिमे सुभूतमक्रण्यत्यन्यतरो ब्रूयात् इम उद्वासे कारिण इमे तिर्भूत्मक्रण्यत्यन्यतरः यदेवेषा पुंसकृतय्याराब्धिः तदन्यतरोऽभिश्रीणाति यदेवेषां दृष्कृतय्याराब्धिः तदन्यतरोपहन्ते ब्राह्मणः सन्धयते अमुमेवादित्यं भ्रातृव्यस्य संविन्दन्ते धन्यमानकं संविन्दन्ते हरिः ओम्।